जी, एक और सुना जाए। भावान्य अष्टकम। न तातो न माता न बंधुर्न दाता न पुत्रो न पुत्री न भृतो न भर्ता न जाया न विद्या न भूति मर्मेव गतिस्तुम गतिस्तुम तमेका भवानी भवाब्ध पारे महादुख भीरु पपात प्रकामी प्रलोभी प्रमत कुस्संसार पास प्रबदं सदाहं गतिस्त्वं गतिस्त्वं त्वमेका भवानी न जानामि दानं न च ध्यानयोगम् न जानामि तन्त्रं न च स्तोत्रमन्त्रं न जानामि पूजां न च न्यासयोगं गतिस्त्वं गतिस्त्वं त्वमेका भवानी। न जानामि पुण्यं न जानामि तीर्थ न जानामि मुक्तिं लयं वा कदाचित् न जानामि भक्ति व्रतं वापि मात गतिस्त्वं कुकर्मी कुसंगी कुबुधि कुदास कुलाचारहीनं कदाचारलीनं कुदृष्टि कुवाक्य प्रबंध सदाहं गतिस्त्वं गतिस्त्वं त्वमेका भवानी। प्रजेशं रमेशं महेशं सुरेशं दिनेशं निशीथेश्वरं वा कदाचित् न जानामि चान्यत् तदाहं शरण्य गतिस्त्वं गतिस्त्वं त्वमेका भवानी। विवादे विषादे प्रमादे प्रवासे जले चानले पर्वते शत्रु मध्ये अरण्ये शरण्ये सदा मा प्रपाहि गतिस्त्वं गतिस्त्वं त्वमेका भवानी। अनाथो दरिद्रो जरा रोग युक्तो महाक्षीण दीन सदा याज्ञवक्त्र विपत्त प्रविष्ट प्रदष्ट मदाहं सदाहं गतिस्त्वं गतिस्त्वं त्वमेका भवानी। जय अष्टभुज अवतार दुर्गा माता जी की जय।